ॐ ॐ ऐं हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरणमयीम् लक्ष्मीं जातवेदो ऐं ॐ ॐ ह्रीं ताम् आवह जातवेदो लक्ष्मीं लक्ष्मीम् यस्यां यस्याम् विन्दे यङ्गामश्वं पुरुषानहम् ह्रीं ॐ ॐ श्रीं अश्वपूर्वाम् रतमद्याम् हस्तिना आदप्रबोधिनीम् श्रियम् देवीमुपहुवये श्रीरमः देवी चुषदाम् श्री श्रीम् ओम् ॐ ओम क्लीम् कांसोऽस्मिताम् हिरण्यप्राकारामार्द्राञ्ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णान्तामिहोपहुवये श्रियम् क्लीम् ओम् ॐ ओम ओम वद वद ओम् चन्द्राम् यशसा शदाज्ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमीं शरणमहम् प्रपद्ये लक्ष्मीर्मेन शतान्त्वाे वद वद ओम् ॐ ओम वाग्वादिनी आदित्यवरेणेतपसोदि जातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुगन्तुमायान्तरायाश्च बाह्या अलक्ष्मीः वाग्वादिनि ओम् ऐम् ओम उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतोऽसराष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे ऐम् ओम् ॐ ओम सौः क्षुक्तिपासामलाञ्ज्येष्ठाम् लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान् ऋणद गृहात् सौः हंसः गन्धद्वारान् दुराधर्शान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहो बहुवयेश्व सोऽहम् ओम् ओम् आम् मनसः काममाकोतिम् वाचः सत्यमशी मही पशूनाम् रूपमन्यस्य मयि श्रीश्रयदायशः आम् ओम् ओम ह्रीं करदमेन प्रजा भूता मयि संभव वासे मे कुले मातरं पद्ममालिनी ह्रीं ओम ओम क्रौं आपस्रजंत स्निग्धानी चिक्लीत वसमे गृहे निच देवी मातरं श्रियं वासे मे कुले क्रौं ओम ओम क्लीं आरतराम् पुष्करिणीम् पुष्टिम् मिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरणमयीन् लक्ष्मीम् जातवेदो महावहा क्लीम् ओम् ॐ ओम श्रीम् आरतरायष्करिणीम् यह अष्टिम् सुवर्णा अम्हे ममालिनीम् सूर्याम् हिरणमयीन् जातवेदो महावहा श्रीम् ओम् ॐ ओम हुम् ताम् महावह जातवेदो लक्ष्मीम् मनपगामिनीम् यस्याम् हिरण्यम् विन्देयङ्गामश्वम् पुरुषानहम् हुम् ॐ ॐ स्वाहा यश्च च प्रयदो भूत्वा जुभूयादाज्जमन्वहम् सूक्तम् पञ्चदश रचञ्च श्रीकामस्तदनञ्च वेद स्वाहा ओम् ॐ ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो महावः ॐ ॐ ह्रीं तां महावः जातवेदो लक्ष्मीं अनवगामिनीं यस्यां विन्दे यङ्गामश्वं पुरुषानहम् ह्रीं ॐ ॐ श्रीं अश्वपूर्वाम् रतमत्याम् हस्तिना आतप्रबोधिनीम् श्रियम् देवीमुपहुवये श्रीरमादेवी चषदाम् श्रीम् ओम् ॐ ओम क्लीम् कांसोऽस्मिताम् हिरण्यप्राकारामार्द्राञ्ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णान्तामिहोपहुवये श्रियम् क्लीम् ओम् ओम् ओम वद वद ॐ चन्द्राम् प्रभासाय शताज्ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमीं शरणमहम् प्रपद्ये लक्ष्मीर्मेन शतान्त्वाे वद वद ॐ ओम। ॐ वाग्वादिनी आदित्यवर्णे तपसोति जातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तुमायान्तरायाश्च बाह्या अलक्ष्मीः ॐ ऐम् उपैतुमान् देवसखकीर्तिश्चमणिना सह प्रादुर्भूतोसराष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे ऐम् ॐ ॐ सौः चक्पिपासामलाञ्ज्येष्ठां लक्ष्मीन्नाशयाम्य